श्री गणेशाय नमः। अथ श्री नारायण स्तोत्र। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने। सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विदूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। हृषीकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च। अच्युताय तुषाराय वीराय च समाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे दुन्दुभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणी धारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। हृषीकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे दुन्दुभये तथा भये सखाय विभवे। भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणी धारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विदूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे सम्भवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणी धारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिंगलाय विदूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। हृषीकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणी धारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विदूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः सर्वभवेशाय भूतभव्यभवाय च। पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विदूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः सर्वभवेशाय भूतभव्यभवाय च। पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च। सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विदूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देव देवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु। नारायणाय शुद्धाय शाश्वताय ध्रुवाय च भूतभव्यभवेशाय शिवाय शिवमूर्तये शिवयोनिः शिवाद्याय शिवपूज्यतमाय च घोररूपाय महते युगान्तकरणाय च विश्वाय विश्वदेवाय विश्वेशाय महात्मने सहस्रोदरपादाय सहस्रनयनाय च सहस्रबाहवे चैव सहस्रवदनाय च शुचिस्रवाय महते ऋतुसंवत्सराय च ऋगयजुःसामवक्त्राय अथर्वशिरसे नमः। ऋषिकेशाय कृष्णाय द्रुहिणोरुक्रमाय च बृहद्वेगाय तारक्ष्याय वराहायैकशृङ्गिणे शिपिविष्टाय सत्याय हर एथ शिखण्डिने हुताशायोर्ध्ववक्त्राय। रौद्रानीकाय साधवे सिन्धवे सिन्धुवर्षघ्ने देवानां सिन्धवे नमः। गरुत्मते त्रिनेत्राय सुधर्माय वृषाकृते सम्राडुग्रे संकृतये विरजे संभवे भवे वृषाय वृषरूपाय विभवे भूर्भुवाय च दीप्तसृष्टाय यज्ञाय स्थिराय स्थविराय च अच्युताय तुषाराय वीराय च शमाय च जिष्णवे पुरुहूताय वसिष्ठाय वराय च सत्येशाय सुरेशाय हर एथ शिखण्डिने बर्हिषाय वरेण्याय वसवे विश्ववेधसे किरीटिने सुकेशाय वासुदेवाय सुस्मिणे बृहदुक्थ्यसुषेणाय युगमे द्वन्द्वभये तथा भये सखाय विभवे भरद्वाजाभयाय च भास्कराय च चन्द्राय पद्मनाभाय भूरिणे पुनर्वसुभृतत्वाय जीवप्रभविषाय च वषट्काराय स्वाहाय स्वधाय निधनाय च ऋचे च यजुषे साम्ने त्रैलोक्यपतये नमः। श्रीपद्मायात्मसदृशे धरणीधारणे परे सौम्या सौम्यस्वरूपाय सौम्ये सुमनसे नमः। विश्वाय च सुविश्वाय विश्वरूपधराय च केशवाय सुकेशाय रश्मिकेशाय भूरिणे हिरण्यगर्भाय नमः। सौम्याय वृषरूपिणे नारायणाग्र्यवपुषे पुरुहूताय वज्रिणे वर्मिणे वृषसेनाय धर्मसेनाय रोधसे मुनये ज्वरमुक्ताय ज्वराधिपतये नमः। अनेत्राय त्रिनेत्राय पिङ्गलाय विडूर्मिणे तपो ब्रह्मनिधानाय युगपर्यायिणे नमः। शरण्याय शरण्याय शक्तिष्टशरणाय च नमः। सर्वभवेशाय भूतभव्यभवाय च पाहि मां देवदेवेश कोऽप्यजोषि सनातनः। एवं गतोऽस्मि शरणं शरण्यं ब्रह्मयोनिनां स्तव्यं स्तवं स्तुतवतस्तत्तमो मे प्रणश्यत। श्रीनारायणार्पणमस्तु।